शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे, सदा वसन्तं हृदयारविन्दे भवं भवामि सहितो नमामि, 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 भवं भवानी सहितो नमामि, भवं भवानी सहितो नमामि। हरि ओं नमः शिवाय। इति श्री शिवमानस पूजा मंत्र शुभारंभ। शुभाय भवतु, शुभानि भवतु। नमः शिवाय, महारुद्राय नमो नमः। ॐ रत्ने कल्पितमासनं हिमजले स्नानं च दिव्याम्बरम् नानारत्न विभूषितं मृगमदा मोदाङ्कितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपदे हृत्कल्पितं दूयताम्। सौवर्ण नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयदधियुतं रम्भाफलं पानकं शाकनमयुतं जलं रुचिकरं कर्पूर खण्डज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोगं व्यजनकं चादर्शकनं निर्मलं विनाभिर्मृदङ्ग कालकलागितं च नृत्यं तथा सास्ताङ्ग प्रणिपतः सतुरितर बहुविधा यतमसामस्तमया समस्तमया सकलपेन समर्पितं तव विभुपूजा गृहाणे प्रभो, तव विभुपूजा गृहाण प्रभो। ॐ इति श्री शिवमानस पूजा मंत्र समाप्तं। मन्त्रहीनं क्रियाहीनं भक्तेन सुरेश्वरे जजपूजितमया देव परिपूर्णं तदास्तु मे। आवाहनं न जानामि, न जानामि तवार्चनां पूजां चैव न जानामि क्षमतां परमेश्वरे। भीमस्यापि रणे भङ्गो मुनिरपि मतिभ्रमा यदि शुद्धमशुद्धं वा मम दोष न विद्यते, मम दोष न विद्यते। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ शान्तिः, ॐ शान्तिः, ॐ शान्तिः।